मात्रं फलतया चिन्तयन्ति ब्रह्म प्राप्तिं न चिन्तयन्ति भवन्ति खलु। अस्माभिः सेवा कर्तव्या, भगवत् प्राप्ति भवतु वा न तद्विषये अस्माकं रुचिः नास्ति। वयं जनसेवां कुर्मः, प्रभुसेवां न कुर्मः। तो ते किं चिन्तयन्ति? केवलं प्रकृतिसम्बन्धमात्रं। न केवलं तावदेव, अस्माकं सत्सङ्गेपि बहवः तथा विद्यन्ते। सेवां कुर्वन्ति परन्तु प्रकृतिसम्बन्धं मात्रमेव चिन्तयन्ति। अनया सेवया मम कोऽपि लाभः भवतु, भगवत्प्राप्तिः भवति वा न तद्विषये वयं न जानीमः। अनया सेवया मया कश्चन लाभः प्राप्तव्यः इत्येवं रूपेण चिन्तयन्ति। तो ते कीदृशाः सन्ति? प्रकृतिसम्बन्धमात्रचिन्तकाः। कीदृशाः ते? प्रकृतिसम्बन्धमात्रचिन्तकाः, न ब्रह्मप्राप्तिं न चिन्तयन्ति। ते अन्धन्तमः प्रविशन्ति ब्रह्मानुभवरहितं कैवल्यं विशन्ति इति भावः। कैवल्यं प्राप्नुवन्ति, ब्रह्मानुभवं न प्राप्नुवन्ति, कैवल्यं प्राप्नुवन्ति। कैवल्यमुक्तिः कुत्र आगता? कैवल्यमुक्तिविषये कुत्र चर्चा कृता इतः पूर्वं? कस्मिन् ग्रन्थे? यतीन्द्रमद्दीपिकायां कैवल्यमुक्तेः लक्षणं किं कीदृशमस्ति उदाहरणपुरस्सरं तत्र प्रतिपादितमासीत्। पतित्यक्तपत्नीत्यायेन क्वचित् कोणे तिष्ठति। यथा पतिः पत्नीं त्यजति चेत् न कोऽपि तां स्वीकरोति खलु। एकेन पुरुषेण त्यक्ता अन्येन कथं स्वीकर्तुं शक्यते? तो सा कुत्र तिष्ठति? गृहेपि गन्तुं न शक्नोति, स्वपत्युः गृहमपि प्राप्तुं न शक्नोति। तो कुत्रचित् समाजे एकस्मिन् कोणे सः गच्छति। लेनोतु प्रकृतिसम्बन्धनिवृत्तिं मात्रं फलतया चिन्तयन्ति न ब्रह्मप्राप्तिं। ते कुत्र प्रविशन्ति? अन्धन्तमः प्रविशन्ति ब्रह्मानुभवरहितं कैवल्यं विशन्ति। तो तत्र ब्रह्मानुभवः नास्ति, कैवल्यमुक्तिः वर्तते। मुक्तिः नास्ति इति न प्रोक्तं। पश्यतु, कैवल्यमुक्तिः कीदृशी मुक्तिः भवति? मुक्तिः इत्युक्ते यद्गत्वा न निवर्तते तद्धाम परमं मम इति मुक्तिः। तो तत्र गत्वापि भगवदनुभवो नास्ति नाम सः ततोपि भ्रष्टः, इतोपि भ्रष्टो जातः। अवगतम्? भगवदनुभवः भवति चेत् कार्याय भवति। यदि न भवति चेत् वयं स्वर्गं गच्छामः अथवा नरकं गच्छामः अथवा पुनः मर्त्यलोकं प्रविशामः। परन्तु अत्र गत्वा आराधनं कृत्वा पुनः भगवत् प्राप्तुं शक्यते खलु। परन्तु कैवल्यमुक्ति इत्युक्ते तत् कैवल्यमुक्ति प्राप्ता, इदानीं तत्रापि गन्तुं न शक्नोति, अत्रापि आगन्तुं न शक्नोति। तो यावत् प्रलयं तावत् तत्रैव तस्य स्थितिः। अतः तत्तु अत्यन्तं दुष्करा, तत्तु कदापि न उपास्य। सा मुक्ति कदापि नोपास्य। किमर्थं? ब्रह्मानुभवरहितं वर्तते। कदाचित् कैवल्यमुक्ति प्राप्ता न भवति, स्वर्गप्राप्तिः भवति चेदपि स्वर्गं वरं। किमर्थं? अत्र स्वर्गात् पुनः वयं पृथ्वीलोकम् आगत्य अथवा नरकात् पृथ्वीलोकम् आगत्य अनन्तरं पुनः भगवदुपासनां कृत्वा वयं भगवद्धाम गन्तुं प्रभवामः। परन्तु कैवल्यमुक्तिः प्राप्ता चेत् यद्गत्वा न निवर्तते, प्रत्यागतिः तु तस्मात् नास्त्येव। अतः तदस्माभिः नोपास्या। ब्रह्मानुभवात् तत् अन्धन्तमः। इदानीं कैवल्यमुक्तिः अन्धन्तमः किमर्थं प्रोक्तं? सापि मुक्तिः खलु। तो मुक्तिः वर्तते, भगवद्धाम एव वर्तते चेत् तत् गाढ अन्धकारयुक्तम् अस्ति इति कथं वक्तुं शक्यते? अवगम्यते? गाढ अन्धकारयुक्तम् इति कथं वक्तुं शक्यते? तो ब्रह्मानुभवः नास्ति खलु तत्र। ब्रह्मानुभवः तत्र नास्ति, अतः सा मुक्तिः तत् अन्धन्तमलोकसदृशः। यत्र भगवदनुभवो नास्ति तत् अन्धकारसदृशमेव खलु। यत्र भगवद् आनन्दो नास्ति तत्र तत्सर्वम् अन्धकारसदृशमेव।
कश्चन पुरुषः अमेरिका गच्छतु नाम, अत्यन्तसमृद्धदेशं प्राप्नोतु नाम, परन्तु हृदि तस्य आनन्दो नास्ति चेत् तत्र गत्वापि सः दुःखितो एव भवति खलु। એને ગમે ત્યાં લઈ જાવ એ દુઃખિત થવાનો છે. તો કૈવલ્ય મુક્તિ પ્રાપકઃ કશ્ચન મુમુક્ષુઃ મુક્તિમ પ્રાપ્તવાન, પરંતુ સા મુક્તિરપી અંધતમ સદૃશી મુક્તિઃ, અંધકાર સદૃશી મુક્તિઃ. અવગતમ? અતઃ તામ અતઃ ઉક્તમ પશ્યતુ બ્રહ્માનુભવ અભાવાત તત અંધંતમઃ. એ લાંબો સમય ચાલશે એટલે બ્લેન્ક થઈ જશે, એ થવા દે જવાનું, બેટરી ઓછી ઉપાડ. બ્રહ્માનુભવ અભાવાત તત અંધંતમ ઇતિ ઉપચર્યતે, ઇતિ ઉપચરણ. યે સંભૂતિમ ઉપાસતે આત્યાંતિક પ્રકૃતિ નિર્મોક ચિંતનમ વિહાય કેવલ બ્રહ્મ સંપત્તિ માત્રમ ચિંતયંતિ તે કસ્યાપી અલાભેન જીવન એવ મુક્તોસ્મીતિ વાદિનઃ ઇવ તતો ભૂય ઇવ અંધંતમઃ પ્રવિશન્તિ. ये केवल संभूति उपासते तो आत्यंतिक प्रकृति विनिर्मोक चिंतनम विहाय प्रकृतेः मोचनं भवतु इति सह न चिंतयति, केवल ब्रह्म संपत्ति मात्रं चिंतयति. ब्रह्म सत्यं जगन् मिथ्या जीवो ब्रह्मैव नापरः इदं जगत् मिथ्या रूपं वर्तते. मिथ्या रूपे विषये अस्माभिः किमर्थं अस्माकं स्पृहा दातव्या? इदं सम्पूर्णं जगत् मिथ्या. तो जगति तले विद्यमानः व्यवहारः सः वैदिको व्यवहारो भवतु अथवा लौकिको व्यवहारो भवतु, धार्मिक व्यवहारो भवतु अथवा अधार्मिक व्यवहारो भवतु, सर्वपि मिथ्या. अतः मया किमपि न कर्तव्यं, केवल भगवत्प्रापणाय यत्नविशेषः मया विधेयः. इत्येवं रूपेण प्रकृति मोचनं न चिन्तयन्ति, केवल ब्रह्मप्राप्तिमेव चिन्तयन्ति. तो तस्य लाभः अन्यः स्वीकर्तुं न शक्नोति खलु. अहं यदि अरे प्रकृति मोचनं किमर्थं मया कर्तव्यम्, इदानीं मया किमपि शास्त्रमपि न पाठनीयं, न पठनीयं, न यज्ञः कर्तव्यः, न पूजा कर्तव्या, न च कश्चित् मया प्रेरणीयः इत्येवं रूपेण वदामि चेत् मम लाभः अन्यस्य कृते कदापि न भवति खलु, कस्यापि अलाभेन. अवगतम्? कस्यापि अलाभेन सः किं चिन्तयति? अहं जीवन एव मुक्तः, जीवन्मुक्तः, मया मुक्ति न प्रापणीया, अस्मिन्नेव जन्मनि मया मुक्ति प्राप्ता वर्तते. मुक्तः अभवं तो मुक्तः बन्धनकारी कर्म न करोति. भवन्तः मुक्ताः साधवः अभूवन् तो गृहस्थानां कर्म बन्धनकारी भवति, तो तद्भवद्भिः न क्रियते खलु. तो मुक्तः जातः तो बन्धनकारी कर्म मया किमर्थं कर्तव्यं? सर्वमपि कर्म बन्धनकारी. मया पूर्वम् अधीतं यतः पाठयामि, बन्धनं पश्यतु, एतदपि बन्धनं. भवन्तः अध्ययनं कुर्वन्ति तो एतत् अध्ययनरूपकर्मणापि अग्रिमे गत्वा अग्रिमेषु समयेषु एतस्यापि बन्धनं कुत्रचित् स्यात् खलु, स्यादेव. तो एतादृशं कर्म मया किमर्थं कर्तव्यम्? अवगतम्? अहं तु जीवन एव मुक्तः इत्येवं रूपेण वादिनः कुत्र गच्छन्ति? ततो भूय इव अन्धन्तमः प्रविशन्ति. अवगतम्? तदपेक्षयापि अन्धे तमसि ते प्रविशन्ति. उपासकस्य गतिचिन्तनं यथा उपासनांगं तथा धूत्वा शरीरम् अकृतं कृतात्मा ब्रह्मलोकम् अभिसंभवानि इत्युक्त प्रकारेण प्रकृति निवृत्ति ब्रह्म प्राप्ति उभय चिंतनम उपासनांगम
इति तयोः एकचिन्तनवैधुर्येऽपि अङ्गवैक्लव्येन उपासनासिद्ध्या पुरुषार्थ अलाभेन एकैकमात्रचिन्तकानां निन्दामात्रे पर्यवस्यति अन्धन्तमः प्रविशन्ति इति। उपासकस्य गतिचिन्तनमत्र कृतम्। तो उपासकस्य गतिचिन्तनं कीदृशं, गतिः कीदृशी, तो यथा उपासनाङ्गं वर्तते तथा तस्य गतिः। उपासना एवं च उपासनायाः अङ्गं यथा भवति तथा तस्य गतिः। अवगतम्? तो यथा उपासना अङ्गं तथा धृत्वा शरीरं कृतं कृतात्मा ब्रह्मलोकमभिसंभवानि इत्युक्तप्रकारेण प्रकृति निवृत्ति ब्रह्म प्राप्ति उभयचिन्तनम् उपासनाङ्गम्। धूत्वा शरीरम् अकृतं कृतात्मा ब्रह्मलोकम् अभिसंभवानि। कृतात्मा पुरुषः ब्रह्मलोकं प्राप्तुं शक्नोति। कृतात्मा नाम यत्किमपि कर्तव्यं तत्सर्वम् अनेन आत्मना कृतं वर्तते, नाम किमपि कर्तव्यं नावशिष्यते। अवगतं? कृतात्मा पुरुषः, कृतकृत्यः पुरुषः। कृतकृत्यः इत्युक्ते कृत्यं सर्वं तेन कृतं। यत्किमपि वर्णाश्रमोचितं कर्तव्यं तस्य जीवने तेन प्राप्तमासीत् तत्सर्वं तेन कृतं। कृतात्मा, आत्मापि कृतः, आत्मोपासनमपि कृतं, अन्यत् सर्वं तु कृतमेव। अवगतम्? मया बद्रीनारायणे नरनारायणयोः दर्शनमपि कृतं। तो तस्य दर्शनं कृतं चेत् तत्र द्वारिकायाः दर्शनं तु कृतमेव स्यात्। अवगतम्? आत्मोपासनमेव कृतं। कृतात्मा पुरुषः सर्वं कृत्यं तेन कृतमेव। यत्किमपि वर्तते वर्णाश्रमोचितं, स्नानं सन्ध्या गायत्री जपश्री विष्णुपूजनम् अकृत्वा वैश्वदेवं च, तो इति प्रोक्तं खलु ब्राह्मणानां कृते। स्नानं सन्ध्या गायत्री जपः विष्णुपूजनम्। अवगतम्? तो एतत् सर्वं कृत्वा ब्रह्मलोकम् अभिसंभवामि, अनन्तरमहं ब्रह्मलोकं प्राप्तुं शक्नोमि इत्युक्तप्रकारेण प्रकृति इत्युक्तप्रकारेण प्रकृति निवृत्ति ब्रह्म प्राप्ति उभय उपासनाङ्गम्। प्रकृतेः निवृत्तिः एवं ब्रह्मणः प्राप्तिः। अवगतं? प्रकृतेः निवृत्तिः। प्रकृति नाम का? गुणत्रयात्मिका प्रकृति। सत्वरजतमो आत्मिका प्रकृति वर्तते, तमात्मिका प्रकृति। तो यत्र सत्वगुणः, यत्र तमोगुणः, यत्र रजोगुणः, यत्र यत्र एतेषां गुणानां प्रभावः वर्तते, तो तस्य सर्वस्यापि परित्यागः। तस्मात् सर्वस्मादपि पश्यन्तु, अत्र परित्यागः इति न प्रोक्तं, निवृत्तिः प्रोक्ता। निवृत्तिः एवं त्यागः, एतदुभयमपि भिन्नं वर्तते। त्यागः इत्युक्ते परिपूर्णरूपेण परित्यागः। निवृत्तिः इत्युक्ते प्रकृतिमण्डले सः तिष्ठति, परन्तु प्रकृतेः स्पर्शः न भवति। अवगतम्? प्रकृतिनिवृत्तः। एवं च ब्रह्मप्राप्तिरपि कर्तव्या। एतद् उभयं चिन्तनम् उपासनायाः कृते अङ्गं वर्तते। एतदुभयमपि उपासनायाः अङ्गम् इति तयोः एकचिन्तनवैधुर्येऽपि अङ्गवैक्लव्येन उपासना असिद्ध्या परमपुरुषार्थ अलाभेन एकैकमात्रचिन्तकानां निन्दामात्रे पर्यवस्यति अन्धन्तमः प्रविशन्ति इति। तो एतत् उभयमपि प्रकृतिनिवृत्तिः एवं ब्रह्मप्राप्तिः
एतत् उभयमपि यदि उपासनायाः अङ्गं वर्तते तो तयोः एकस्य वैधुर्यभावः नाम नाशभावः, वैधुर्येऽपि विनाशेऽपि तयोः एकं यदि विनष्टं भवति, प्रकृतिनिवृत्ति विनष्टा भवतु अथवा ब्रह्मप्राप्ति विनष्टा भवतु, तो यथा अङ्गवैक्लव्येन उपासनापि सिद्धा भवितुं नार्हति। एकम् अङ्गमेव विकलं चेत् मम पादद्वयम् अस्ति, चरणद्वयं वर्तते, इतः पद्भ्यां मया साधुआश्रमं गन्तव्यं, तो परन्तु मम पादवैक्लव्यं चरणवैक्लव्यं वर्तते चेत् साधु आश्रमरूपसाध्यस्य प्राप्तिं कर्तुम् अहं शक्नोमि? अवगतं? यदि अङ्गं विकलं वर्तते चेत् किमपि अन्यत् अङ्गत्वेन स्वीकर्तव्यं भवति, परन्तु विना अङ्गं साध्यस्य प्राप्ति कदापि न भवति। व्हील्चेर् माध्यमेन गन्तव्यम् अथवा तद् दण्डेन मया गन्तव्यं, परन्तु केनचित् साधनेन मया गन्तव्यम्। अतः अङ्गवैक्लव्यवैधुर्येऽपि अङ्गवैक्लव्येन उपासना असिद्ध्या, उपासना एव सिद्धा नास्ति चेत् परमपुरुषार्थस्य प्राप्तिः लाभः कथं भवितुम् अर्हति? अतः एकैकस्य चिन्तकानां निन्दामात्रे पर्यवस्यति अयं मन्त्रः। कः मन्त्रः? अन्धन्तमः प्रविशन्तीति। स्पष्टम्? एकवारं पठन्तु मन्त्रम्। अन्धन्तमः प्रविशन्ति ये सम्भूतिमुपासते ततो भूय इव ते तमो यौ सम्भूत्यागुम्रताः। चतुर्दशः मन्त्रः। त्रयोदशः मन्त्रः। अन्यदेवाहुः सम्भवात् अन्यदाहुरसम्भवात् इति शुश्रुमधीराणां येनस्तद्विचचक्षिरे। संभवात् अपि अन्यत् फलम् आहुः, असंभवात् अपि अन्यत् फलम् आहुः इति शुश्रुमपूर्वेषां शुश्रुमधीराणां येनस्तद्विचचक्षिरे। धीराणां नाम विद्वदग्रेसराणां मुखात् अस्माभिः एतत् वयं शुश्रुमः, अस्माभिः श्रुतं वर्तते। विद्याग्रेसराणां, विद्वदग्रेसराणां, ज्ञानाग्रेसराणां, भगवत्स्वरूप अवगमने अग्रेसराणाम् एतेषां मुखात् इदं रहस्यम् अस्माभिः श्रुतं वर्तते। अतः ये नस्तद्विचचक्षिरे तस्य व्याख्यानम् अस्माभिः अत्र इदानीं क्रियते। तस्य उपासनस्य व्याख्यानम् अस्माभिः इदानीं क्रियते। आ पेला मंत्र जेवो छे, अन्य देवाहुर्विद्यया अन्यदाहुरविद्यया इति शुश्रुमपूर्वेषां येनस्तद्विचचक्षिरे। अतः भाष्यकारापि अधिकं किमपि चिन्तनं न कुर्वन्ति। एतस्य मन्त्रस्य त्रयोदशस्य मन्त्रस्य भाष्यं सुबोधिनी टीका पृष्ठसंख्या 250-100। संभवात् केवलकर्मतः अन्यत् एव मोक्षसाधनमाहुः, असंभवात् आत्मनः उपास्यमानात् आत्मोपासनादीत्येतत् केवलात्मोपासनादीति भावः अन्यदेवाहुः मोक्षसाधनमाहुः इति शुश्रुमधीराणां ये नस्तद्विचचक्षिरे व्याख्यातम्। केवलकर्मतः मोक्षसाधनम् अन्यदाहुः, असंभवात् नाम आत्मनः उपास्यमानात् आत्मोपासनात् इत्येतत् केवल आत्मोपासनात् इति भावः अन्यदाहुः मोक्षसाधनमाहुः। मोक्षसाधनं किम्? संभवादपि अन्यत् वर्तते, असंभवादपि अन्यत् वर्तते इति विद्वद्भिः आहुः इति अस्माभिः श्रुतं। तो तस्मात् उत्तमं फलं किं? सम्भूत्यापि अन्यत् फलम्, असम्भूत्यापि अन्यत् फलं। तो अस्माभिः किं प्राप्तव्यं? किमपि प्राप्तव्यं तथा वा?
ન તથા ન યદ્વા અન્યદા એવાહુ સંભવાત અર્થાત બ્રહ્મ પ્રાપ્તિ રૂપાત ફલ પર્વણઃ ચિંત્યમાનાત બ્રહ્મ પ્રાપ્તિ ચિંતન માત્રાત ઇત્યર્થઃ અન્યદેવ મોક્ષ સાધનમાહુઃ અસંભવાત પ્રતિબંધક નિવૃત્તિ માત્ર ચિંત્યમાનાત પ્રતિબંધક નિવૃત્તિ ચિંતન માત્રાત ઇત્યેતત અન્યદેવ મોક્ષ સાધનમ આહુઃ. અથવા જો પ્રથમ અર્થ સંભૂત્યાપી મોક્ષ સાધનમ અન્યત અસંભૂત્યાપી અન્યત ઉભાભ્યામપી મોક્ષ સાધનમ અન્યદેવ વર્તતે. અન્ય અર્થ કः અત્ર સંભવાત બ્રહ્મ પ્રાપ્તિ રૂપ ફલ પર્વણઃ ચિંત્યમાનાત બ્રહ્મ પ્રાપ્તિ ચિંતન માત્રાત ઇત્યર્થः. केवल ब्रह्म प्राप्ति चिंतन मात्रादपि फल प्राप्ति ही न भवति. एवं च प्रतिबंधक निवृत्ति मात्र चिंतन मात्रादपि एतस्य मोक्ष साधनस्य मोक्षस्य प्राप्ति ही भवितुं नार्हति. अन्यदेव वर्तते. આનાથી પણ અલગ છે ને આનાથી પણ અલગ છે. આના એકથી પણ અલગ છે અને આના એકથી પણ અલગ છે. येन तत् मोक्ष साधनम् अनुसंधान विशेषं विचचक्षिरे उक्तवन्तः तेषां धीराणां वचनं वयं शुश्रुम. एतादृशानां धीराणां वयम् इदानीं वचनम् अस्मिन्नेव अग्रिमे मन्त्रे वयं शुश्रुमः. न केवलम् इष्टप्राप्तिचिन्तनम् अनिष्टनिवृत्तिचिन्तनं वा मोक्षाय किन्तु उभयचिन्तनम् अपेक्षितम् इति भावः. उभयचिन्तनम् अपेक्षितम्. केवल एकेन न भवति. इष्टप्राप्तिचिन्तनम् अथवा अनिष्टनिवृत्तिचिन्तनम् अनयोः एकस्य चिन्तनमात्रेणैव मोक्षः तथा न उभयचिन्तनम् अपेक्षितम्. एतदपि कर्तव्यम् एतदपि कर्तव्यम् इति भावः. स्पष्टम्. अन्यदेवाहुः सम्भवात् अन्यदावाहुरसम्भवात् इति शुश्रुमधीराणाम् येनस्तद्विचचक्षिरे. अग्रिमः मन्त्रः वयं श्वः पश्यामः. अद्य तावदेव भवति. હવે 1-2 દિવસમાં